अथ सप्तमोऽध्यायः। हरिः ओम्। उग्रश्च भीमश्च ध्वान्तश्च धुनिश शाश्वांश्च विक्षिपः स्वाहा अग्निगुहृदयनाशनिगुहृदयाग्नेन पशुपतिं कृष्णहृदयेन भयं जघ्ना सर्वं मतस्नाभ्यामिशानं मन्युना महादेवमन्तः पर्शव्येनो ग्रन्देवं वनिष्ठुना वसिष्ठहनुः सिंहिनीकोशाभ्याम् उग्रल्लोहितेन मित्रग्ं स्रौवर्तेन रुद्रं द्रौर्वर्तेन द्रं प्रकीडेन मरुतो बलेन साध्वा साध्यान् प्रमुदा भवस्य कण्ठगुरुद्रास्यान्तः पार्श्वमहादेवस्य जगृषभस्य वनिष्ठुः पशुपतेः पुरी तत् लोमभ्य स्वाहा लोमभ्य स्वाहा त्वचे स्वाहा त्वचे स्वाहा लोहिताय स्वाहा मेदोभ्य स्वाहा मागुषेभ्य स्वाहा स्नावभ्य स्वाहा स्तभ्य स्वाहा मदभ्य स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रयासाय स्वाहा संजासाय स्वाहा व्यासाय स्वाहोद्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा घर्माय स्वाहा निष्कृत्यै स्वाहा प्रायश्चित्यै स्वाहा भेकजाय स्वाहा जिमाय स्वाहा अन्ताय स्वाहा मृतवे स्वाहा ब्रह्मण्ये स्वाहा ब्रह्मत्याय स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्यागुं स्वाहा इति हरि ओम् तत्सत् सप्तमोऽध्यायः। नमः सम्भवाय च मयो भवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः। नमः पार्वतीपतय। हर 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 महादेव शंभो।